ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्दम् अथ अष्टाविंशोऽध्यायः। नारद उवाच सैनिका भयनाम्नो ये बर्हिष्मन्दिष्टकारिणः प्रज्वारकालकन्याभ्यां विचेरुरवनीं इमां तयेकधातुरभसा पुरञ्जनपुरीं नृप रुरुधुर्भौमभोगाढ्यां जरत्पन्नगपालितां कालकन्यापि बुभुजे पुरञ्जनपुरं फलात् ययाभिभूतः पुरुषः सद्यो निस्सारतां यात् तयोपभुज्यमानां वै यवनाः सर्वतोदिशं द्वार्भिः प्रविश्य सुभृशं प्रार्थयन् सकलां पुरीं तस्यां प्रभिड्यमानायाम् अभिमानी पुरञ्जनः अवापोरुविधां स्थापान् कुटुम्बी ममताकुलः कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हृतैश्वर्यो गन्धर्वयवनैर्बलात् विशीर्णां स्वपुरीं वीक्ष्य प्रतिकूलाननाधृतान् पुत्रान् पौत्रानुगामात्यान् जायां च गतसौहृदाम् आत्मानं कन्यया ग्रस्तं पञ्चालानरिदूक्षितान् दुरन्तचिन्तामापन्नो न लेभे तत्प्रतिक्रियाम् कामानभिलषन्दीनो यातयामांश्च कन्यया विगतात्मगतिस्नेहः पुत्रदारांश्च लालयन् गन्धर्वयवनाक्रान्तां कालकन्योपमर्दितां हातुं प्रचक्रमी राजा तां पुरीमनिकामतः भयनाम्नो अग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः ददाह तां पुरीं कृत्स्नां भ्रातुः प्रियचिकीर्षया तस्यां सन्दह्यमानायां सपौरौ सपरिच्छदः कौटुम्बिकः कुटुम्बिन्या उपातप्यत सान्वयः यवनो उपरुद्धायतनो ग्रस्तायां कालकन्यया पुर्यां प्रज्वारसंसृष्टः पुरपालोऽन्वतप्यत न शेके सोऽवितुं तत्र पुरकृच्छ्रोर्विपतुः गन्तुमैच्छत्ततो वृक्ष कोटराधिवसानलात् शिथिलावयवो यर्हि गन्धर्वैर्हृतपौरुषः यवनैररिभिराजन् उपरुद्धोरुरोधः दुहितृः पुत्रपौत्रांश्च जामि जामातृपार्षदान् स्वत्वावशिष्टं यत्किञ्चिद् गृहकोशपरिच्छदम् अहं ममेति स्वीकृत्य गृहेषु कुमतिर्गृही दध्यौ प्रमदयाधीनो विप्रयोगवुपस्थिते लोकान्तरं गतवती मय्यनाथकुटुम्बिनी वर्तिष्यते कथं त्वेषा बालकान् अनुशोचति न मय्यनाशिते भुङ्क्ते नास्नाते स्नाति मत्परा मयि रुष्टे सुसन्त्रस्ता भर्त्सिते यत वाग्भयात् प्रबोधयति मा विज्ञं व्युषिते शोककर्षिता वर्त्मैतद्गृहमीधीयं वीरसूरपि नेष्यति ततं नु धारकाधीना दारकीर्वा परायणाः वर्तिष्यन्ते मयि गति भिन्ननावयि वो दधौ एवं कृपणया बुद्ध्या शोचन्तमतदर्हनं ग्रहीतुं कृतधीरेणं भयनामाभ्यपत्यत
पशुवद्यवनैर्येषः नीयमानस्वकं क्षयम् अन्वद्रवन्ननुपताः शोचन्तो वृषमाथुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यथा तं एवानुपुरी विशीर्णा प्रकृतिं गतां विकृष्यमानः प्रसभं यवनेन बलीयसा नाविन्दत्तमसाविष्टः सखायं सुहृदं पुरः तं यज्ञपशवो अनेन संज्ञप्ता ये दयाळुना कुठारैश्चिच्छिधुः क्रुद्धाः स्मरन्तोमीवमस्य तत् अनन्तपारे तमसि मग्नो नष्टस्मृतिः समाः शाश्वतीरनुभूयार्तिं प्रमदासङ्गदूषितः तां एव मनसा गृह्णन् बभूव प्रमदोत्तमा अनन्तरं विदर्भस्य राजसिंहस्य वेश्मनि उपयेमे वीर्यपणां वैदर्भीं मलयध्वजः युधि निर्जित्य राजन्यान् पाण्ड्यः परपुरञ्जयः तस्यां स जनयान् चक्रे आत्मजामसि ते क्षणां यवीयसः सप्तसुतान् सप्तद्रविडभूभृतः एकैकस्याभवत्तेषां राजन्नर्बुदमर्बुदं भोक्ष्यते यद्वंशधरैः महीमन्वन्तरं परम् अगस्त्यः प्राग्दुहितरम् उपयेमि धृतव्रतां यस्यां दृढच्युतो जातः इद्मवाहात्मजो मुनिः विभज्य तनयेभ्यः क्ष्मां राजर्षिर्मलयध्वजः आरिरादयिषुः कृष्णं स जगामकुलाचलं हित्वा गृहान् सुतान् भोगान् वैदर्भी मदिरेक्षणा अन्वधावत पाण्ड्येशं ज्योत्स्नेव राजनीकरं तत्र चन्द्रवसा नाम ताम्रपर्णी वटोधका तत्पुण्यसलिलैर्नित्यम् उभयत्रात्मनो मृजन् कन्दाष्टिभिर्मूलफलैः पुष्पपर्णैस्तृणोदकैः वर्तमानशनैर्गात्र कर्षणं तपास्तितः शीतोष्णवातवर्षाणि क्षुत्पिपासे प्रिया प्रिये सुखदुःखे इति द्वन्द्वानि अजयत् समदर्शनः तपसा विद्यया पक्व कषायो नियमैर्यमैः युयुजे ब्रह्मण्यात्मानं विजिताक्षानिलाशयः आस्ते स्थाणुर्यवैकत्र दिव्यं वर्षशतं स्थिरः वासुदेवे भगवती नान्यद्वेदोद्वहन् रतिं स व्यापकतयात्मानं व्यतिरिक्ततयात्मनि विद्वान् स्वप्न इवामर्ष साक्षिणं विररामः साक्षाद् भगवतोक्तेन गुरुणा हरिणा नृप विशुद्धज्ञानदीपेन स्फुरता विश्वतोमुखं परे ब्रह्मणि चात्मानं परं ब्रह्म ततात्मनि वीक्षमाणो विहायेक्षाम् अस्मादुपररामः पतिं परमधर्मज्ञं वैदर्भीमलयध्वजं प्रेम्णा पर्यचरद्भित्वा भोगान् सा पतिदेवतां क्षीरवासा व्रतक्षामा वेणीभूतशिरोरुहा बभावुपपतिं शान्ता शिखा शान्तमिवानलम् अजानति प्रियतमं यदोपरतमङ्गना सुस्थिरासनमासाद्य यथा पूर्वम् उपाचरते
यथा नोपलभेताङ्घ्रौ ऊष्मानं पत्युरर्चति आसीत् संविघ्नहृदया यूतभ्रष्टा मृगीयताम् आत्मानं शोचति दीनम् अबन्धुं विक्लवाश्रुभिः स्तनावासिच्य विपिने सुस्वरं प्ररुरोधसाम् उत्तिष्ठोत्तिष्ठ राजर्षे इमां बुदधि मे कलाम् दस्युभ्यः क्षत्रबन्धुभ्यो बिभ्यतिं पातुमर्हसि एवं विलपति बाला विपिनेऽनुगता पतिं पतिता पादयोर्भर्तु रुदत्यश्रूण्यवर्तयत् चितिं दारुमयीं चित्वा तस्यां पत्युः कलेवरम् आधीप्य चानुमरणे विलपन्ति मनोदधे तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान् सान्त्वयन् वल्गुना साम्ना तामाहरुधतिं प्रभो ब्राह्मण उवाच का त्वं कस्यासि को वायं शयानो यस्य शोचसि जानासि किं सखायं मां येनाग्रे विचचर्तः अपि स्मरसि चात्मानम् अविज्ञातसखं सखे हित्वा मां पदमन्विच्छन् भौमभोगरतो गतः हंसावहं च त्वं चार्य सखायौ मानसायनौ अभूतामन्थरावौ कः सहस्रपरिवत्सरान् स त्वं विहाय मां बन्धो गतो ग्राम्यमतिर्महीं विचरन् पदमद्राक्षीः कयाचिन्निर्मितं स्त्रियां पञ्चारामं नवद्वारम् एकपालं त्रिकोष्टकं षट्कुलं पञ्चविपनं पञ्चप्रकृतिस्त्रीधवं पञ्चेन्द्रियार्ता रामा द्वारः प्राणा नवप्रभो तेजोभन्नानि कोष्ठानि कुलम् इन्द्रियसङ्ग्रहः विपनस्तु क्रियाशक्तिः भूतप्रकृतिरव्यया शक्त्यधीशः पुमांस्त्वत्र प्रविष्टो नावबुध्यते तस्मिंस्त्वं रामया स्पृष्टो रममानो श्रुतस्मृतिः तत्सङ्गादीदृशीं प्राप्तो दशां पापीयसीं प्रभो न त्वं विदर्भदुहिता नायं वीरसुहृद्भव न पतिस्त्वं पुरञ्जन्या रुद्धो नवमुखे यया माया ह्येषा मया सृष्टा यत्पुमांसं स्त्रियं सतीं मन्यसे नो भयं यद्वै हंसौ पश्यावयोर्गतिम् अहं भवान् न चान्यस्त्वं त्वमेवाहं विचक्ष्व भोः न नौ पश्यन्ति कवयः छिद्रं जातुमनागपि यथा पुरुषात्मानम् एकमादर्श चक्षुषोः द्विधा भूतमवेक्षेत तथैवान्तरम् आवयोः एवं समानसो हंसो हंसेन प्रतिबोधितः स्वस्तस्तद्व्यभिचारेण नष्टामाप पुनः स्मृतिं बर्हिष्मन्येतदध्यात्मं पारोक्ष्येन प्रदर्शितं यत्परोक्षप्रियो देवो भगवान् विश्वभावनः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने अष्टाविंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।